ॐ अस्य श्रीदुर्गादेव्याः सहस्रनामस्तोत्रस्य भगवन्नारदर्षिः अनुष्टुप् छन्दः आद्याशक्तिर्भगवती मूलप्रकृतिर्देवता महामाया शक्तिश्चतुर्वर्गफलप्राप्तये विनियोगः। विद्युद्दामसमप्रभां मृगपतिं स्कन्दस्थितां भीषणां कन्याभिः करवालखेटविलस ध्वस्ताभिरासेवितां हस्तैश्चक्रगदाशिखेटविशिखां गुणं तर्जनीं बिभ्राणमनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ दुर्गा शिवा क्षमाधात्री लोकमाता शिवप्रिया ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा आद्यावाणी वेदमाता देवमाता दयाद्युतिः विद्यापुष्टिस्तथा तुष्टिः क्षुधा निद्रा विभावरी मन्त्रमाया महाशक्तिर्विद्या विद्या विपन्नगा सर्वमन्त्रमयी सिद्धिः सर्वविद्यामयी तथा लक्ष्मीर्वाणी च काली च वाग्भवा भवनप्रिया कळकण्ठी कम्बुकण्ठी वेणुवीणापरायणा ताळा ताळवती देवी नानाप्राणप्रिया सदा विजया च जया जाति जननी जलसायिनी विनीता विष्णुमाता च विश्वमातातिपाचिका ब्रह्माणि विमला रौद्री ज्येष्ठा जाया च वासिनी वसना वासना क्रोडा कुब्जिका चाप्सरा तथा कळा कजळी केका च कामाक्षा च क्षमावती तीव्रा बलप्रदा धात्री त्रिजगज्जननी नदी दानपात्री चाभिमता त्रासिनी त्रासनाशिनी निम्ननाभिर्भिन्नपाणिर्वल्लभा वलदायिनी त्रिनेत्रा जगतां माता सत्या सत्या सुधा स्मृतिः विस्मृतिर्विपृथुः प्रेमा प्रेमशास्त्रविशारदा धनपुत्रविलासा च चण्डिका कमलासना यादवी यदुकन्या च चञ्चला चपला तथा द्विनेत्रानेकनेत्रा च त्रिनेत्रा च सुनेत्रिका पोषणा पोषिका पोषा बलहानिकरी विधिः धीधृतिर्धनदादीना दानवी निधिरूपिणी अतसी पुष्पवर्णाभा गौरी सर्वप्रियङ्करी भानुमती सती पात्री त्रैलोक्यजननी जामाता यमरूपा च जामाता प्रियवादिनी नीतिरुचिः सुरुचिश्च विरुचिश्च रुरुस्तथा ऋतिप्रिया रतिकरी रतिदा रतिवर्धिनी सर्वदा रतिसन्तुष्टा सर्वदा च रतिप्रिया लयरूपा महारूपा सर्वमन्त्रवती सुधा शोभना शोभनाङ्गी च सुकुमारी शिवातनुः बालिका च कुमारी च कुङ्कुमाङ्गविलासिनी सुकुलीना चापर्णा च शोभनाङ्गी शुभातनुः कुमारी पूजकप्रीता कुमारी प्रीतिदायिनी कुमारी सेविका संज्ञा कुमारी मुखवर्धिनी वज्रमूला तद्गुणा च सद्गुणा गुणपूजिता सगुणा निर्गुणा क्षेमा गुणभेदकरी क्रिया कैशोरी च किशोरस्था किशोरपुरवासिनी किशोरस्था किशोरी च किशोरपुरपूजका युवती च युगायुग्मा यौवनस्था युगानुगा युगमाला युगकरी युगस्था युगपूजका युवती रमणप्रीता युवत्या सह संयुता अमाकला सहस्रा च शशिरेखा शिखाशिखी आशारूपा चन्द्रकला चन्द्रकान्ति समप्रभा अमृता मानदा पुष्टा तुष्टिः पुष्टिरतिधृतिः शशिनी चन्द्रिका कान्तिर्ज्योत्स्नाश्रीः प्रीतिरङ्गदा पूर्णा पूर्णामृता कामदायिनी कुमुदा कला अनेकरूपिणी रूपा अनेकस्वरदायिनी बलाका विलया वेला वेला संख्या विधिप्रिया सुरुचिः सुरुचिस्तुत्या सत्या सत्यवती सती अमलाकलसंस्था च सुमान्या मानदायिनी माननीया सदा मान्या सर्वसत्त्वप्रिया तनुः। शौण्ढप्रिया रतिकरी कालाक्षी कालरूपिणिः। अकाला च सुकाला च कालदा कालदायिनी सर्वकालक्षयकारी सर्वकालविलासिनी। अनुरूपा बृहद्रूपा सुरूपा रूपवर्जिता जगति जगतां माता जगन्मान्या जयावती। जनयित्री जयजात्रा सर्वत्र जयदा सुधा विशङ्का च सुशङ्का च शङ्कानेका सुवर्जिता। निर्जितारिर्जघन्या च उन्मना सर्वमङ्गला अपर्णा पार्वती दुर्गा मृडानी चण्डिकाम्बिका। विभावरी विशेषज्ञा विशिष्टफलवर्धिनी औषधिर्वैद्यमाता च चिकित्सा च चिकित्सिका। कलावती वर्णमयी वेदमज्जग्निवल्लभा क्रियावती रन्तु तनुः सुषुम्ना रसिका रमा। कालीकृष्णा कृपापूता नौकायं सङ्गवादिनी छिन्ना तारा च नीला च तथा एकजटप्रिया। उग्रतारा यशोदा च भेरुण्डा कुलसुन्दरी प्रीता च नवदुर्गा च दूरादुरनिवासिनी। कान्तारवासिनी काम्या कमनीयस्वभाविनी काकिनी चपला देवी तथा कार्षापणप्रिया। तङ्का मुद्रा च तङ्कास्था तलस्था च सुतल्पिका गुह्यकाली महाकाली भद्रकाली कलावती। अतितल्पा महातल्पा सुतल्पा शोभना तथा बिन्दुचक्रवासिनी च सावित्री भुवनेश्वरी। एकपद्मा एकनेत्रा एकदा लक्ष्यदायिनी कोटिज्ञाधनरूपा च धनधान्यविवर्धिनी। दुर्गा च दुर्गरूपा च दुर्गे देवी नमस्तुते। ओंकारी चैव ह्रींकारी रन्तु माता बलप्रदा ह्रींकारी च श्रींकारी च ह्रींकारी बीजरूपिणी। स्त्रींकारी ह्रींकारी चैव सर्वमन्त्रमयी स्मृतिः सुस्मृति स्मृतिरूपा च रतिरूपा बलप्रदा। सर्वशास्त्रमयी देवी नानार्थप्रभवा तनुः बला च बालिका खेला बाला च बहुला बलिः। अर्थप्रिया अर्थकरी त्रिकूटा कूटरूपिणी त्रिकूटस्था पञ्चकूटा सर्वकूटशरीरिणी। अनेका बहुनेत्रा च एकनेत्रा त्रिनेत्रिका चन्द्रानना महागौरी गर्भाशय निवासिनी। गर्भाशया जरायुस्था स्वेदजा चाण्डजा तथा उद्भिदा चण्डरूपा च अरुणा रक्तदन्तिका। रम्भा मेना उर्वशी च योनिदेशनिवासिनी। ईडा सुषुम्ना पिङ्गळा गन्धारी च कुहुः पुनः अलम्भूषा हस्तिजिह्वा नളിनी च इडावती। वैखरी शक्तिरूपा च षट्चक्रविनिवासिनी षट्चक्रभेदानन्दा च परमामृतसम्भवा। चन्द्रमण्डलमध्यस्था कालरूपा गुणाकरा सूर्यमण्डलमध्यस्था सूर्यमण्डलवासिनी। अरुणा वरुणा चेष्टा सूर्यकान्तिर्दिवागतिः तपिनी तापिनी धूमा मरीचिर्ज्वलिनी रुचिः। सुषुम्ना भोगदा विश्वाराधिनी धारिणी क्षमा नानाऋतुमयी देवी नानाऋतुविनिर्मिता। बहुला बहुधा विज्ञा अज्ञानज्ञानदायिनी मनुज्ञा ज्ञानहानिश्च भेरुण्डा भैरवीति च। सुन्दरी पररूपा च कलावती च पूतना राक्षसी डाकिनी देवमयी देवविभूषणा। जया वृद्धा वेदमाता वृद्धस्था वृद्धरूपिणी देवयानी सती पात्री विचित्रा चित्ररूपिणी। चित्ररेखा च कुष्माण्डी कुम्भकर्णविनाशिनी। उग्रचण्डा च प्रचण्डा च चण्डमुण्डवधोचिता निशुम्भशुम्भहननी रक्तबीजविनाशिनी। मधुकैटभहन्त्री च विश्वस्य भयनाशिनी चण्डदैत्यविनाशा च कैटभी कपटेश्वरी। कपटा कपटक्रूरा विकृतिः कृतिनाशिनी कंसासुरविघाती च बकासुरविनाशिनी। पूतना प्राणहन्त्री च केश्यसुरविनाशिनी कालयवनहन्त्री च जटासुरविनाशिनी। धेनुकारिष्टहन्त्री च तथा शोकविनाशिनी। कालनेमि वधोर्युक्ता सर्वायुधसमन्विता अलक्ष्मी लक्ष्मीरूपा च सर्वलक्ष्मी समन्विता। मेघमाता स्वमाता च श्वसिता मित्रनाशिनी। कौशल्या कैकेयी नित्या मन्थरा बहुधा तथा सरस्वती च गायत्री द्रौपदी च सुभद्रिका उत्तरा चैव गान्धारी जगद्धात्री वपुः प्रिया चित्रिणी चैव कुष्माण्डी प्रभावती रतिप्रिया जया विकद्रुः कद्रुश्च प्रलेभा राक्षसी तथा हिडिम्बाबकरूपा च जुकी मृद्वी कृपावती मनोन्मनी माननीया गुणातीता मनोहरा मोहिनी मोहिका मोहरूपा च सर्वमोहिनी नप्त्री पात्री देवहूतिः सत्या च सत्यवादिनी सत्यभामा च माला च भूषणी भूषणावती कूटा च बायसी वाणी पुंसो नारी कृषिक्रिया अनेकरूपा रूपा च बहुरूपा बहुप्रदा जया दुर्गा प्रभा सत्या शाकटी शकटप्रिया अतिचिल्ला महाचिल्ला स्वखेळा कृपणावती कृपणा भिन्न पाणिश्च कुन्ती कुन्दाकवासिनी धनुः करा च पाशी च पाशहस्ता गदाधरी खट्वाङ्गधारिणी धीरा बाणपुङ्खानुवर्तिनी गया काशी सती सीता अलका अलकप्रिया पङ्गुभद्रा च कापाळी पद्मा चैव वसुन्धरा पुण्यपुण्या कटीनाशा विपाशा मदनावती कावेरी सरिता सत्या देववती च वेदिका सुघना चैव आयुर्दा तथा भङ्गवती प्रिया अनेकवती सर्वास्ता बन्धुरा पर्वतात्मजा अद्रिजा गिरिजा मेना गौरी सर्वज्ञभाविका लक्ष्मीरूपा च कमला तथा पद्मावती शुभा ब्रह्मपुत्रप्रिया देव ब्रह्मन्द्रैः परिपूजिता निदिग्धिका स्पृशिकैषी व्याघ्रविद्या चिकित्सिका अणुश्च अणुरूपा च रथ्या च स्वरवाहिनी सर्वयानमयी सत्या सर्वरूपा बलप्रदा शुभा शङ्कररूपा च शङ्करी कमलप्रिया कामचारी कामगम्या कामभावविवर्धिका अकामा चैव कामा च कामराजेश्वरी क्रिया सुन्दरी शर्वरी साध्वी स्तवनीया तिथिप्रिया पंचमी च तथा षष्ठी चाष्टमी नवमी तथा चतुर्दशी कुहुश्चैव स्कन्दा षष्ठी च पूर्णिमा नक्षत्ररूपिणी ध्येया सर्वनक्षत्ररूपिणी अश्विनी भरणी चैव रोहिणी रेवती तथा नक्षत्रगणरूपा च सर्वपर्वतवासिनी त्रिसन्ध्यवासिनी सन्ध्या चाशुभा च शुभप्रदा चित्रावती भवा नित्या नित्यानन्दस्वरूपिणी जयदा जयमान्या च जिता बान्धवनाशिनी जनयित्री जगन्मात्रा जन्मभूमि कृचालया सर्वस्था च पर्वता च वायवी दैत्यरूपिणी कुपुरस्थिता चैव दानवेन्द्रविनाशिनी देवमाता देवकन्या देवपत्नी दितिप्रिया दुर्गतिः सुगतिर्विद्या दानवादनरूपिणी राधिका बलदा विश्वा विश्वमाता बलप्रदा कुमुदा गणरूपा चाम्बिका मङ्गलचण्डिका विशेषज्ञा विशेषस्था सर्वा सर्वेषु संस्थिता कालरात्रि कुब्जिका च चण्डमुण्डा महातपाः इन्द्राणी च दीर्घनेत्रा सुनेत्रा च सुलक्षणा दीर्घघोणा सुघोणा च महाघोणा स्वरूपिणी सुदती स्वनुगन्त्री चालका दन्तस्वरूपिणी अगन्धा गन्धरूपा च बहुगन्धा सुगन्धिका नानावाद्यरता देवी वाद्यरूपा विदेशिनी विराळी नागरी भूमा शिवप्रिया च शङ्करी गृहिणी जननी गुह्या चाति गुह्या च गोपिका सर्वशास्त्रमयी शक्तिरक्षरी वर्णमालिका ह्रीं श्रीं गां गां च गन्धारी लता तनुः प्रिया तनुः वेत्रपाणिर्वेत्रकरी विचित्रा विभ्रमा तथा ललिता ललना ज्योतिर्योक्षिद्रूपा युगात्मिका मुक्ता माणिक्यवैदुर्यस्पर्शरूपवती रतिः विनिद्रा विनिता दाना दानरूपा तरङ्गिणी पुरुषाङ्गी पुरस्त्री च पुरुषा च प्रिया तनुः चञ्चला चपला बाला बालक्रीडावती विभुः सत्कृता देशभाषा च गाथा गायनसम्भवा बलिमाता बलितुल्या सुबलिर्बलिरूपिणी रक्तपाना रक्तरुचिः सुरुचि रुचिरानना सर्वमण्डलमध्यस्था सर्वमण्डलवासिनी अग्निरूपा चाग्निवर्णा चाग्निसम्भव सम्भवा। ज्वलिनी ज्वालिनी चैव शालिनी विस्फुलिङ्गिनी सुश्रीः स्वरूपा कपिला हव्यकव्यवहा तथा कव्यस्था कव्यरूपा च कव्यः कव्यदायिनी पितृभूमि चरीभूमि रणदा रणदायिनी कुलध्येया कुलशया कपटा कपटाकृतिः क्षीणाङ्गी कुलिशाङ्गी च वज्राङ्गी वज्रसम्भवा नृमण्डस्रग्विनी स्रग्वी सुरूपा रूपवर्जिता शिवदूती भूतपतिर्विभूतिर्भीषणानना कौलिनी महिमा प्राप्तिः प्राकाम्या महिमा तथा ईशित्वा च वशित्वा च तथा कामा वशायिता इष्टसिद्धिरसिद्धा च सुसिद्धा चूर्ध्ववासिनी मत्स्य प्राणा मत्स्य मांसपरायणा शारदा साधक प्राणा साधक प्राणदायिनी विनीता विनया प्रेमा कृमि कीट पतंगिका भुजंग भूषणा काली भुजंग वरशालिनी सुमतिः कुमतिः कृष्णा कृष्णवेषा कृशोदरी दिगस्थानादिनवती दरिद्रा द्रविणी द्रवा सुदरिद्रा दरिद्रा च तपोयुक्त तपप्रिया महाबीजा बीजकरी सर्वबीजस्वरूपिणी निर्बीजा जनका जन्या जगज्जीवनरूपिणी जीवात्मा परमात्मा च चात्मा तनु विवर्जिता अर्चिता प्रणता ध्याना ध्यानगम्या तपस्विनी पुण्यात्मा पुण्यरूपा च सर्वपापविनाशिनी राजपुत्री राजपत्नी राजमाता रजोवती भङ्गभञ्ज भयाभाना भावना भुवनप्रिया भवानी भाविनी भव्या भवभार्या सदा गतिः ऋद्धिदा बुद्धिदा चैव शक्तिदा मुक्तिदा सती वाग्देवी वरदा माया महामाया विभूतिनी विकटाक्षा कापटिका सर्वदा जयदायिनी उच्चैश्रवा हयानां च मनुष्याणां नराधिपः रसना सुमतिः सत्या धनानां च धनञ्जया तेजस्विनी च नित्या च अकार चाक्षरा तथा मकारा चैव ओंकार श्रीकार चण्डकारिका ओंकारी च वर्णमाला पंडिता पंडितप्रिया इन्द्रियाणां च इन्द्राणि महामोक्षप्रदायिनी शरणानां भवेद्वामा रामारम्भा प्रियावती तपुङ्गवारिणी अर्धनारी ब्रह्मस्वरूपिणी सृष्टिरूपा च आद्या च पररूपा पराजया अजरूपा अजश्रेष्ठा अयोनिश्चाज संभवा विमुखा सुमुखा वस्या वृक्षे अश्वत्थरूपिणी सर्वमाया शेषमाया सर्वशास्त्रप्रवर्तिका कपाटा कपटा कुप्या कुप्य पर्वतवासिनी कैलासवासिनी कीर्ति नृत्य कीर्तनि तत्परा पुष्पप्रिया च पुष्पा च अनघा अर्घ्यरूपिणी सर्वशत्रुक्षयकरी सर्वतत्त्वेषु वत्सला औजटा घटरूपा च अलडा जडवर्जिता अनेकनाम्नि चानाम्नि सर्वनाम विवर्जिता ज्योतिर्ब्रह्ममयी साक्षात् शब्द ब्रह्मस्वरूपिणी सर्वशब्दक्षयकरी सर्वतत्त्वेषु संस्थिता वीणावाद्यमयी वेश्या अचिश्च सुरुचिस्तथा मुनिश्च साधुपुत्री च कृतद्युतिस्ततः परा चाण्डाली बायसी बाला बाल्या च बलभद्रिका बलानां मादका मान्या बलस्थानातिगौरवा पृथिवी च तथा गीता त्रिपथा सामगायिनी सामवेदवती सीमा सामवेदविलासिनी कौटुम्बी च कुटुम्बी च कमलनयनालता सुभद्रा कुन्तला कुन्ती श्रीः सल्लोकेषु भङ्करी अभ्यन्तरा बहिस्था च नानामाया विधायिनी शायिनी शायिका माता प्रमाता मातृकामतिः रसाना च रसज्ञा च शब्दस्था प्रणयस्तथा वर्णानां ब्राह्मणः साक्षात् धान्यानां शालिरुत्तमा शस्यानां शालिकलया नेत्राणां काशिका तथा ह्रदानां सागरः संज्ञा रत्नानां काञ्चनं तथा नगानां मेरुरुद्दिष्टा पर्वतानां हिमालयः नारायणी च नारीणां वेश्यानामुर्वशी तथा रत्नानां पद्मरागा च मुनीनां कपिलाकृति शास्त्रेषु भारती गीति परहंसेषु भावितः पुष्पेषु करवीराख्या देवी नारायणः स्मृतः नदीनां जह्नुतनया अपत्यानां पुत्ररूपिणी पुलस्त्यः पुलमोऽप्युक्तः मासे मेषश्च पार्वती। धनानां च कुबेरश्च पतिनी पतिनीपतिः गतिर्गतिमताञ्चैव विश्वस्ता च प्रमाणिका शर्वाणी तामसी ज्ञेया रसनामृतवत्सला अनिश्वासा च निःश्वासा ताम्बूलपूरितानना चंद्रिका चंद्रकांती च ततश्चंद्रकरिक्रिया।